अथ अष्टमोऽध्यायः। नमो भगवते वासुदेवाय। मैत्रेय उवाच सत्सेवनीयो बत पूर्वंशो यल्लोकपालो भवत्प्रधानः बहुविधेहाजित कीर्तिमालां पदे पदे नूतन यशि भीषणं सोऽहं नृणां शूलसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदा साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवस्तात्वमतः परस्य कुमारमुख्या मुनयो नोपरिशन् सोमेव धीष्णं बहुमानयन्तं यं वासुदेवाभिधमामनन्ते प्रत्यधृताक्षां भुजकोशमीश दुर्मीलयन्तं विबुधोदयाय स्वधुन्युदार्द्रैः जषजटाकलापै रूपस्पृशन्तश्चरणोपधानं पद्मं यदर्चन्त्यहि राजकन्याः सप्रेम नाना बलिभिर्वराथाः मुहुर्गृणन्तो वचसानुराग स्खलत् पदेनाशिकृतानि तदीयः किरीटसहस्रमणिप्रवेग पर्द्योतितोद्दामफणा सहस्रं प्रोक्तं किल तद् भगवत्तमेन निवृत्तिधर्मभिरताय तेन सनत्कुमाराय स चापृशः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायन पारमहंसमुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेऽन्विताय पराशरायाथ बृहस्पतेश्च प्रवाच मह्यं सदयालुरुक्तो मुनिः पुलस्तेन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स सदा लवे नित्यमनोव्रताय उदाकृतं विषमिदं तदासीद् यन्निद्रमया मीलितदृङ्यमीलयत् अहीन्द्रतल्पे दिशयान एकः कृतक्षणस्वात्मरतौ निरीह स्वन्तशरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सलिले पदेशे यथा नलोदारुणिरुद्धवीर्यः शत्रुयुगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रो लोकानपीतां दृश्ये स्वदेहे तस्यार्थ सूक्ष्माभिनिविष्टदृष्टे रन्तर्गतोऽर्थोरजसातनीयान् गुणेन कालानुगतेन विद्ध्वा सूष्यंस्तदाभिद्यत नाभिदेशात् सपद्मकोशः सशोधतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्युतय नर्कैवात्मयोनिः तल्लोकपद्मसौ एव विष्णुः प्राविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयं भुवं यं स्म वदन्ति शोभुत् तस्यां च चाम्भोरुहकर्णिकायामवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृतनेत्रश्चत्वारि लोभेनुदिशम्मुखानि तस्माद्युगान्तः श्वसनावघूर्ण जलोर्मिचक्रात् सलिलाद्विरूढं उपासितकञ्जमो लोकतत्त्वं नात्मानमद्धा विददादिदेवः कयेश योषा वहमब्जपृष्ठ यत्र कुतो वाब्जमनन्यदप्सु अस्ति यदस्तादिह किञ्चनैत दधिष्ठितं यत्र सतानुभाव्यं सहितमुद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश तत्खरनाल नाभिं विचिन्वंस्तदबिन्दताजः तमस्य पारे विदुरात्मसर्गं विचिन्नतो भूत्सुमहां तृणेभिः यो देहभाजां भयमीरयाणः परिक्षीणोत्यायुरजस्य हेतिः ततो निवृत्तो प्रतिलब्धकामः स्वदेशमासाद्य पुनः सदेवः सनिर्जितश्वासनिवृत्तचित्तो न्यसीददारूढसमाधियोगः कालेन शोधपुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदये बभात मुपश्यतापश्यत यन्न पूर्वं मृणालगौराय तस्येषभोग पर्यङ्क एवकं पुरुषं शयानं फणातपत्रायुतमूर्ध्नरत्न द्विभिर्हतध्वान्तयुगान्तत्वये प्रेक्षां क्षिपन्तं हरितोपलाद्रेः सन्ध्याभ्रनिवेरुरुक्ममूर्ध्नः रत्नोदधारौ सदिशौ मनस्य वनसजो वेणुभुजाङ्घ्रिपाङ्घ्रे आयामतो विस्तरतः स्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणां शुकानां कृतश्रिया पाशितवेषदेहं पुंसां स्वकामाय विविक्तमार्गै रभ्यर्चतां कामदुगाङ्घ्रिपद्मं प्रदर्शयन्तं कृपया नखेन्दु मयूखभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनाधरबिम्बभाषा प्रत्यर्हयन्तं सुनसेन शुभ्रा कदम्बपिञ्जलपिशङ्गवाससा स्वलङ्कृतं मेखलयानितमे हारेण चानन्तधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन पराधे केयूरमणि प्रवेग पर्यस्तदोर्दण्ड सहस्रशाखम् अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्र महेन्द्र भोगैरविरधिवीतवल्सम चराचरौको भगवन् महेन्द्रबन्धुं सलिलोपगूढं किरीटशास्त्र हिरण्यशृङ्ग माविर्भवत्कौस्तुभरत्नगर्भं निवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमया वनमालया हरिं सूर्येन्दुवायुग्न्यगमं त्रिधामभिः परिक्रमत्प्राधनिकै दुरासदं तर्हेव तन्नाभिशरः सरोज
सरोज मात्मानमं भव शोषणं च ददर्श देव जगतो विधाता नाथ परं लोक विसर्ग दृष्टि सकर्म बीजं रजसो परक्तः प्रजा शिक्षणीय देव दृष्ट्वा अस्तौ विसर्गाभिमुखस्तमीड्यो व्यक्तव्रतमन्यभिवेशितात्मा श्रीमदात्मा प्राणी पालन संहिता स्कंदे अष्टमोध्याय श्री हरये नमः श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिहे विवशामितमेत देव गोविंद दामोदर माधवेदि गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणे गोविंद दामोदर माधवेति। ओम श्री भगवान वाच ज्ञानं परमगुह्यं यद्विज्ञान समन्वितं सरहस्यं तदङ्गं च गृहाण गदितं मया यावन्नं यथा भाव यद्रूपगुणकर्मक तथैव तत्त्वविज्ञानमस्तु ते मदनुग्रहात् अहमेवासमेवाग्रे नान्यद्यत् सत्सत्परं पश्चादहं यदेतच्च योगशिष्ये तस्मैहं ऋतेथमेव प्रतीयते न प्रतीयते दात्मने तद्विद्यादात्मनो मायं यथा वासो यथा तमः यथा महन्ति भूतानि भूतेषु च वचेषु प्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञासं तत् जिज्ञासुनात्मनः अन्वये व्यतिरेकाभिं यच्छात् सर्वत्र सर्वदा एतन्मतं समाधिश्च परमेण समाधिना भवान् कल्प विकल्पेषु न विमोहति करिचित्। ओम हरि ओम तत्सत्। ओम नमो भगवते वासुदेवाय। आनंदकंद श्री कृष्ण भगवान को जय।